वार्ता प्रसारणी अथ वार्ताः। लोकसभा निर्वाचनस्य तृतीय चरण निर्वाचने अद्य दश राज्यानां एकस्य केन्द्र शासित प्रदेशस्य च 93 आसनेषु भवेत् मतदानम्। प्रधानमन्त्रिणं नरेन्द्र मोदिनम् अथ गृहमन्त्रिणम् अमितशाहं समेत्य केचन प्रमुखाः अपि अद्य कुर्युः मतदानम्। आहत्य 31,13,000 प्रत्याशिनः सन्ति प्रत्याशिनः। अमितशाह ज्योतिरादित्य सिंधिया मनसुख मंडाविया प्रह्लाद जोशी इत्येतान् समेत्य विपक्षे दिग्विजय सिंह डिंपल यादव सुप्रिया सुले प्रभृति नेतॄणां नैर्वाचनिक भाग्य निर्णयः अद्य। आगामिषु चतुर्षु चरणेषु निर्वाचनाय प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रचारः प्रवर्तमानः। अद्य मध्यप्रदेशस्य धार अथ खरगोन इत्यत्र प्रचारं कृत्वा महाराष्ट्रस्य अहमदनगरे बीड इत्यत्र च कुर्यात् प्रचाराभियानम्। ऐषमः निर्वाचनाय विरोधिदलानि अपि सर्वथा सक्रियानि। झारखण्डराज्ये राहुल गांधी बिहारराज्ये च तेजस्वी यादवः अद्य कुर्यात् प्रचारम्। उत्तर प्रदेशे मायावती अखिलेश इत्येतान् समेत्य अन्ये अपि सन्ति प्रचारकार्ये संलग्नाः। अन्तिम चरण निर्वाचनाय अद्य प्रकाशिता भवेत् अधिसूचना। जून मासिके प्रथमे दिने अष्ट राज्यानां 57 आसनेषु भविष्यति मतदानम्। अद्य प्रभृति नामांकनं कुर्युः प्रत्याशिनः। मद्यनीतिगत प्रवञ्चना प्रकरणे आरोपिणः अरविन्द केजरीवालस्य याचिकायां शीर्षन्यायालये वादश्रवणम् अद्य। लोकसभा निर्वाचनानि आलक्ष्य सहायतायै विचारः भवितुमर्हति। गाजाक्षेत्रे संघर्षविरामे अनिश्चितता अनुवर्तते। इज़राइल देशस्य रफायाम् अभियानम् अनुवर्तते इति निर्णयः। बांग्लादेश यात्रायां भारतीय महिला क्रिकेट दलस्य विजयः। चतुर्थ स्पर्धायां बांग्लादेश दलं 55 धावनांकैः पराजितम्। श्रृंखलायां 4-1 इत्यंकैः भारतीय दलं अग्रे। लोकसभायाः तृतीय चरणे अद्य यत्र नैकेषां दिग्गज नेतॄणां भाग्य निर्णयः भवेत् तत्रैव नैके दिग्गज नेतारः अद्य स्वीय मताधिकारस्य प्रयोगमपि कुर्युः। प्रधानमन्त्री नरेन्द्र मोदी अथ च गृहमन्त्री अमितशाहः अद्य मतदानं कुरुतः। प्रधानमन्त्री प्रातः अहमदाबादे स्वीय मताधिकारस्य प्रयोगं कुर्यात्। तत्रैव केन्द्रीयमन्त्री अमितशाहः अपि अहमदाबादे मतदानं कुर्यात्। अद्य गुजरात राज्यस्य सर्वेषु लोकसभासनेषु मतदानं भवेत्। लोकसभा निर्वाचनानां एतस्मिन् महापर्वणि केषुचित् स्थानेषु विधानसभा निर्वाचनानि अपि आयोज्यन्ते। ओडिशा राज्ये विधानसभा निर्वाचनाय अद्य नामांकनान् वीक्षणस्य दिनमस्ति। ओडिशा विधानसभायै निर्वाचनानि चतुर्षु चरणेषु मे मासस्य 23, 20, 25 तारिकायां अथ च जून मासस्य प्रथमतारिकायां भविष्यति। लोकसभा निर्वाचनानां अन्तिमाय सप्तमचरणाय अद्य नामांकनम् आरप्स्यते। नामांकनं पूरयितुम् अन्तिमतिथिः मे मासस्य 14 दिनाङ्कः अस्ति। तत्रैव मे मासस्य 17 दिनाङ्कं यावत् नाम प्रत्यावर्तितुम् अन्तिमा तिथिः अस्ति। एतस्मिन् चरणे 7 राज्यानाम् अथ च एकस्य केन्द्रशासितप्रदेशस्य 57 लोकसभासनेषु जून् मासस्य प्रथमे दिनाङ्के मतदानं भविष्यति। तृतीये चरणे अनेके केन्द्रीयमन्त्रिणः पूर्वमुख्यमन्त्रिणः नैर्वाचनिकरणे सन्ति। गान्धीनगरात् केन्द्रीयगृहमन्त्री भाजपादलस्य प्रत्याशी च अमितशाहः, गुनातः ज्योतिरादित्य सिंधिया, धारवाड़तः प्रह्लाद जोशी, राजकोटातः परशोत्तम रूपाला, पोरबन्दरात् डॉक्टर मनसुख मांडविया, उत्तरी गोवातः श्रीपाद यशो नाइकः नैर्वाचनिकरणे योक्ष्यन्ति। तत्रैव विदिशातः पूर्व मुख्यमंत्री शिवराज सिंह चौहानः, राजगढ़ात् दिग्विजय सिंहः,
बेलगामतः जगदीश शेट्टारः, हावेरीतः बसवराज बोम्बई इत्येतेषां राजनीतिकभाग्यस्य निर्णयः अद्य तावत् भवेत्। लोकसभा निर्वाचनस्य तृतीय चरणाय एकादश राज्यानां केन्द्रशासित प्रदेशानां च 93 आसनेषु अद्य मतदानं निर्धारितमस्ति। एतदर्थं सर्वसज्जताः कृताः सन्ति। तावत् मतदातृदलानि मतदानकेन्द्रेषु प्राप्तानि सन्ति। तृतीय चरणात्मकं मतदानमपि शान्तिपूर्णरीत्या भवेत्। एतदर्थं आरक्षिभिः प्राशासनिकैः च क्षेत्रेषु सर्वसज्जताः पूर्णाः कृताः सन्ति। प्रातः 7 सायं 6 यावत् मतदानम् अद्य भवेत्। प्रधानमंत्री नरेन्द्र मोदी गतदिने ओडिशा राज्यस्य गंजम इत्यत्र जनसभां संबोधितवान्। सः उक्तवान् यत् भाजपा दलं यत् कथयति तत् कृत्वा प्रदर्शयति। अत्र हि प्रशासने संघटिते सति भाजपा दलं पूर्णशक्त्या सर्वासु घोषणासु कार्याचरणं करिष्यति। असौ तत्रैव उद्धृतवान् यथा त्रिपुरा राज्ये यत्र 30 वर्षाणि यावत् कम्युनिस्ट अथ कांग्रेस इत्येतेषां प्रशासनमासीत् तत्र च स्थितिः अभद्रा आसीत्। परं यदा त्रिपुरावासिभिः भाजपा दलाय तत्र अवसरः कल्पितः तदारभ्य 5 एव वर्षेषु महत्कार्यं जायमानमस्ति। फलतः त्रिपुरायां तीव्रगत्या विकासः प्रवर्तमानः अस्ति। पूर्वं विधिव्यवस्थायै उत्तरप्रदेशस्य अपकीर्तिः भवति स्म। परं यदारभ्य अस्माकं प्रशासनमागतं योगीवर्यः यदारभ्य दायित्वग्रहणम् अकरोत् तदारभ्य उत्तरप्रदेशः विकासं कुरुते। प्रधानमंत्री तत्र एतदपि उक्तवान् यत् जून मासिके चतुर्थे दिनांके बीजेडी प्रशासनस्य अन्तिमं दिनं भवेत्। असौ उक्तवान् जून मासिके षष्ठे दिनांके भाजपा दलीयः कश्चन मुख्यमंत्रिपदाय निर्धारितः भवेत्। दशमे च दिनांके भुवनेश्वरे भाजपा दलीयस्य मुख्यमंत्रिणः शपथवचन समारोहः भवेत्। भाजपा दलीयः वरिष्ठः नेता अमितशाहः पश्चिम बंगाल प्रवासावधौ कृष्णानगरे एकां नैर्वाचनिक मार्गप्रचारयात्रां कृतवान्। प्रचारयात्राकाले तत्र लोकानां सम्मर्दः दृष्टिङ्गतः। भाजपा दलेन कृष्णानगरतः राजवंशीया राजमाता अमृता रॉय इत्येषा प्रत्याशित्वेन उद्घोषिता अस्ति। मार्गप्रचारयात्रायाः अवसरे अमृता रॉय इत्येषा अपि लोकाभिवादनं कृतवती। एतस्मिन् निर्वाचनक्षेत्रे मतदानं तावत् चतुर्थे चरणे मे मासस्य 13 दिनांके भविष्यति। 99-2000 वर्षे भाजपा दलम् एतस्मिन् निर्वाचनक्षेत्रे द्वितीये स्थाने आसीत्। अथ च तृणमूल कांग्रेस दलीया महुआ मोहित्रा इत्येषा एतस्मात् आसनात् विजयं प्राप्तवती आसीत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः स्वीय हिमाचलयात्रावधौ धर्मशाला स्थितस्य केन्द्रीय विश्वविद्यालयस्य 7 दीक्षांत समारोहे सम्मिलिता अभवत्। एतस्मिन् समारोहे राष्ट्रपतिवर्या उत्कृष्ट छात्राणां सम्माननं कृतवती। एतस्मिन् अवसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः विद्यार्थिनः सकारात्मक दिक् प्रति अग्रेसरणाय प्रेरयन्ती अवदत् यत् कुमार्गः कियान् अपि सुलभः भवेत् तथापि कुमार्गस्य अनुसरणं कथमपि नैव करणीयम् इति। प्रत्येक व्यक्ति के अंदर अच्छाई और बुराई दोनों की संभावनाएं होती। मैं चाहती हूं कि आप सभी विद्यार्थी कितने भी मुश्किल परिस्थिति में हो बुराई को कभी भी हावी ना होने देना। बुराई का मार्ग कितना भी सुगम क्यों ना हो हमेशा अच्छाई का ही पक्ष लेना। करुणा कर्तव्यनिष्ठा और संवेदनशीलता जैसे मानवीय मूल्यों को अपने जीवन का आदर्श बनाए। इन मूल्यों पर आधारित आपका जीवन सफल होने के साथ साथ सार्थक भी जरूर होगा। केन्द्रीय मंत्री अथ च अमेठी लोकसभा क्षेत्रतः भाजपा दलस्य प्रत्याशिनी स्मृति ईरानी गौरीगंज इत्यत्र पत्रकारैः सह संवादं कृतवती। तत्र सा राहुल गांधीम् आलक्ष्य आलोचितवती। तया उक्तं यत् यैः 99-2000 वर्षे लोकाः लुण्ठिताः ते साम्प्रतम् अमेठी इत्यत्र स्वीय योग्यतां दर्शयितुम् इच्छन्ति। सा अवोचत् यत् निर्वाचनेषु अमेठी रायबरेली इत्येतयोः आसनयोः कांग्रेस दलस्य पराजयः निश्चितः भविष्यति।
भाजपा दल से तमिलनाडु राज्य अध्यक्ष अन्नामलाई इत्यस्य कथनमस्ति यत् दक्षिण भारते लोकसभा निर्वाचनेषु मोदिनः प्रभावः अतिमात्रमस्ति। भाजपा दलं मानांकाधिकेन अंतरालेन जेतुं तत्र संभावना अस्ति इति सः उक्तवान्। उत्तराखंड राज्ये मे मासस्य दशम दिनांकात् चतुर्धाम यात्रा समारप्स्यते। गंगोत्री यमुनोत्री बदरीनाथ केदारनाथ धामसु यत्र प्रतिवर्षं लक्षशः श्रद्धालवः दर्शनार्थम् आयान्ति, तत्रैव चतुर्धाम प्रति आस्थावतां लाभं स्वीकृत्य केचन अध्यन्तर्जालं लुण्ठनमपि कुर्वन्ति। आन्लैन् माध्यमेन पञ्जीयनं ये कारयन्ति तादृशेभ्यः तीर्थयात्रिभ्यः प्रमुखतया एते लक्ष्ये स्थापयन्ति। तीर्थयात्रिणां हानिः न स्यात् तदर्थं सर्वसज्जताः तत्र क्रियमाणाः सन्ति। एसटीएफ साइबर अपराध सम्बद्धस्य आरक्षिस्थात्रस्य उपाधीक्षकः अंकुश मिश्रः संसूचितवान् यत् गृहमन्त्रालयेन अथ साइबर क्राइम विभागेन एतावता 670 जालपुटाः स्थगितीकृताः सन्ति इति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।